नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् प्रजेतसां कथाः इति 19विंशतितमदशकात् समुद्धृतः प्रथमः श्लोकः अहमत्र पठामि। पृथोस्तु नप्ता पृथुधर्मकर्मढः प्राचीनबर्हिर्युवतौ शतद्रुतौ प्रजेतसो नाम सुचेतसः सुदान् अजीजनत्वत् करुणाङ्गुरानिव। पृथोः तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिः युवतौ शतद्रुतौ प्रजेतसः नाम सुचेतसः सुदान् अजीजनत् तद् करुणाङ्गुरान् इव। पृथोः नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिः शतद्रुतौ युवतौ प्रजेतसः नाम सुचेतसः सुदान् करुणाङ्गुरान् इव त्वद् अजीजनत्। राज्ञः पृथोः पौत्रसुतः धर्मिष्ठः सत्कर्मशीलश्च प्राचीनबर्हिः तस्य पत्न्यां शतद्रुतौ भवतः कारुण्यम् अङ्गुरन् इव सत्स्वभावयुक्ताः प्रजेतसः इति नाम्ना दशपुत्रान् जनयामास। इति श्लोकस्य सारांशः। धन्यवादः।